जलदश्यामाः सार्ङ्गज्याघातकर्कशाः त्रैलोक्यमण्डपस्तम्भाः चत्वारो हरिबाहवः। पूर्वं तु विचारितं गौः शुक्लश्चलोडित्थः इत्यादौ चतुष्टयी शब्दानां प्रवृत्तिः इति महाभाष्यकारः। इतः अग्रिमा पंक्तिः वर्तते परमाण्वादीनां तु गुणमध्यपाठात् पारिभाषिकं गुणत्वम्। अस्यां पंक्तौ परमाण्वादीनाम् इति पदं प्रयुक्तं वर्तते। अस्य पदस्य घटकं परमाणु इति पदं यदस्ति तद्भावे निर्दिष्टं। परमाणु शब्देन अत्र परमाणुत्वं ग्राह्यम्। अतः अर्थः भवति परमाणुत्वादीनां। केचन धर्माः सन्ति यथा परमाणुत्वं, यत् परमाणुत्वं परमाणु शब्दस्य प्रवृत्ति निमित्तं वर्तते, परमाणु शब्दस्य संकेतितः अर्थः वर्तते। एवमेव विभु शब्दः वर्तते यस्य विभुत्वं संकेतितः अर्थः भवति। परम महत् शब्दः वर्तते तत्र परम महत्त्वं परम महत् शब्दस्य प्रवृत्ति निमित्तं भवति। परमाण्वादि शब्दानां संकेतिताः परमाणुत्वादयः ये उपाधयः सन्ति ते किं जातिरूपाः सन्ति अथवा गुणरूपाः सन्ति इति विचारणीयं भवति। अत्र परमाणुपदबोध्य परमाणुत्वेन अत्र परमाणुषु वर्तमानः पारिमाण्डल्यनामकः गुणः ग्राह्यः वैशेषिकमते। तो परमाणुषु पारिमाण्डल्यं तत्र गुणः अस्ति। पारिमाण्डल्यं किं वर्तते? तर्हि संकेत टीकायां लिखितं यत् परमाणुनिष्ठं वर्तुलत्वं वर्तते। वर्तुलाः परमाणवः भवन्ति, अतः परमाणुनिष्ठं यत् वर्तुलत्वं वर्तते तदेव पारिमाण्डल्यम् अस्ति। अन्ये व्याख्यान्ति यत् पारिमाण्डल्यम् अणुपरिमाणं वर्तते। परमाणोः परिमाणम् अणुः स्वीक्रियते। अत्र परमाणुगतं यत् वर्तते अणुपरिमाणं तद अणुपरिमाणं गुणः वर्तते। वैशेषिक सूत्रे हि अणुपरिमाणस्य महत्परिमाणस्य
ह्रस्व परिमाणस्य दीर्घ परिमाणस्य च पाठः गुणमध्ये कृतः वर्तते। वैशेषिक सूत्रम हस्ति अणु महत् दीर्घम ह्रस्वं च इति। अतः अत्र प्रश्नः भवति, परमाणु शब्दस्य प्रवृत्ति निमित्तं यत् वर्तते परमाणुत्वं, यद् अणुपरिमाणं वर्तते इति स्वीक्रियते, अथवा परमाणुगतं परमाणुत्वं यत् वर्तते तत् परमाणुत्वं जातिः अस्ति। परमाणुत्वं आकाशादिगतं परममहत्त्वं विभुत्वं वा गुणः वर्तते अथवा जातिः वर्तते इति विचारः अत्र प्रवर्तते। तत्र वैशेषिक मते परमाणुनिष्ठः परमाणुत्वरूपः यः धर्मः स जातित्वेन स्वीकर्तुं न शक्यते। परमाणुषु वर्तमानं परमाणुत्वं जातिः नास्ति। यतो हि परमाणुत्वस्य परमाणुनिष्ठस्य परमाणुत्वस्य पृथिवीत्वादिभिः जातिभिः सांकर्यं भवति। सांकर्यं जातेः बाधकत्वं भवति इति सिद्धान्तः वर्तते। यथा उक्तम् अस्ति, व्यक्तेरभेदः तुल्यत्वम् इत्यादि। व्यक्तेः अभेदः अपि जातिबाधकः, तुल्यत्वम् अपि जातिबाधकः भवति। संकरोऽवस्थानवस्थितिः, संकरः अनवस्था स्वरूपहानिः इति जातिबाधकाः सन्ति। तत्र परमाणुनिष्ठस्य परमाणुत्वस्य जातित्वं सांकर्येण बाध्यते। सांकर्यं पृथिवीत्वादिना भवति। कथं? तर्हि उच्यते, घटे पृथिवीत्वम् अस्ति किंतु परमाणुत्वं नास्ति। यदि तत्र परमाणुत्वं भवेत् तर्हि घटस्य परमाणुवत् साक्षात्कारः न भवेत्। एवं पृथिवी कार्यभूते घटे पृथिवीत्वं तु वर्तते किंतु परमाणुत्वं नास्ति। एवं परमाणुत्व व्यतिरिक्तं स्थलं घटरूपं पृथिवीत्वस्य वर्तते। एवं जल परमाणु, तेजः परमाणु, वायु परमाणु च परमाणुत्वम् अस्ति किंतु तत्र पृथिवीत्वं नास्ति। अतः परमाणुत्वस्य जलादि परमाणवः तादृशानि स्थलानि सन्ति यत्र पृथिवीत्वं नास्ति। एवं परमाणुत्वाभाववति घटे पृथिवीत्वं वर्तते। पृथिवीत्वाभाववति
जलादि परमाणौ परमाणुत्वं च अस्ति। एवं परमाणुत्वस्य पृथिवीत्वस्य च पृथक् अवकाशः लब्धः। किन्तु पृथिव्याः ये परमाणवः भवन्ति तत्र परमाणुत्वम् अपि भवति, पृथिवीत्वं च अपि भवति। अत्र पृथिवी परमाणौ पृथिवीत्वेन सह परमाणुत्वस्य साङ्कर्यं वर्तते। पृथ्वी परमाणुरूपाधिकरणे पृथिवीत्वस्य परमाणुत्वस्य च स्थितिः अस्ति। एवं पृथिवीत्वेन परमाणुत्वस्य साङ्कर्यं जातम्। एवमेव अप्त्वजात्यापि परमाणुत्वस्य साङ्कर्यं भवति। तत्र कार्यभूतासु अप्सु अप्त्वं भवति, किन्तु परमाणुत्वं तत्र न भवति। पृथिव्यादि परमाणौ अप्त्वं न भवति, किन्तु परमाणुत्वमेव भवति। परन्तु अपरमाणौ जल परमाणौ अप्त्वम् अपि भवति, परमाणुत्वम् अपि भवति। एवं चतुर्णां पृथिव्यादि द्रव्याणां परमाणुषु परमाणुत्वस्य क्वचित् पृथ्वीत्वेन, क्वचित् अप्त्वेन, क्वचिच्च तेजस्त्वेन, क्वचिच्च वायुत्वेन साङ्कर्यं भवति। अतः तेषां मते परमाणुत्व धर्मः जातिः नास्ति, अपितु सधर्मः जाति भिन्नः वर्तते। किंच यदि परमाणुत्वं जाति स्यात् तदा पृथिवीत्वापेक्षया स परसामान्यं मने परजातिः स्यात् अथवा अपरसामान्यं स्यात् इति विचारणीयं भवति। एकस्मिन् पदार्थे यत्र नाना जातयः भवन्ति तत्र एका जातिः व्याप्या भवति, अपर सामान्य रूपा भवति, पुनश्च अन्या जातयः पर सामान्य रूपाः भवन्ति। यथा घटे पृथिवीत्वं वर्तते, एवं घटे घटत्वम् अपि जातिः अस्ति। द्रव्यम् अपि घटः वर्तते, अतः तत्र द्रव्यत्वम् अपि जातिः वर्तते। सत्ता सामान्यं तु सर्वत्र भवत्येव। तत्र घटे घटत्वं यत् वर्तते तत् सर्वापेक्षया अपरसामान्यं वर्तते। घटत्वापेक्षया पृथिवीत्व जातिः व्यापिका अस्ति, पृथिवीत्वापेक्षया द्रव्यत्व जातिः तत्र व्यापिका अपरसामान्य रूपा वर्तते। एवं सत्ता सामान्यं तु तत्र व्यापकम् एव भवति। अल्पदेशे या जातिः वर्तते सा एव अपरसामान्यम् उच्यते।
यथा घटत्वं सर्वेषु घटेषु एव वर्तते, किंतु शरावादयः ये सन्ति पार्थिवाः पदार्थाः तेषु अपि पृथिवीत्वं भवति, किंतु तत्र घटत्वं न भवति। अतः पृथिवीत्वं व्यापकं वर्तते घटत्वापेक्षया। तत्र नियमः वर्तते यत्र अपरसामान्यं भवति तत्र परसामान्यं भवत्येव। एवं यदि परमाणुत्वं घटत्वापेक्षया परसामान्यं स्वीक्रियते, अब तर्हि यत्र घटत्वम् अस्ति अपरसामान्यं तत्र परमाणुत्वेनापि भाव्यम्, किंतु यत्र घटत्वम् अस्ति तत्र परमाणुत्वं नास्ति। अतः परमाणुत्वं घटत्वस्य व्यापकं परसामान्यं वर्तते इति स्वीकर्तुं न शक्यते। एवमेव परमाणुत्वम् अपरसामान्यं वर्तते इत्येतदपि स्वीकर्तुं न शक्यते। यतोहि परमाणुत्वं यदि अपरसामान्यं तर्हि घटत्वं परसामान्यं भवेत्। तर्हि जलादौ तु परमाणुत्वं भवति, किंतु तत्र घटत्वं नास्ति। एवं परमाणुत्वस्य अन्येन सामान्येन अर्थात अन्यया जात्या परापर भावस्य व्यवस्था अपि न भवति। परमाणुत्वं यदस्ति तत्र परत्वं स्वीकरणीयम् अथवा अपरत्वं स्वीकरणीयम् इति व्यवस्था न संगच्छते। अतः वैशेषिक मते परमाणुत्वं जातिः नास्ति इति सिद्धान्तः वर्तते। किंच तर्हि परमाणुगतं परमाणुत्वं यदस्ति तत् परमाणुत्वेन किं ग्राह्यं? तर्हि उक्तं वर्तते परमाणुत्वं तत्र पारिमाण्डल्यं वर्तते। पारिमाण्डल्यं नाम अनुपरिमाणं वर्तते अथवा वर्तुलत्वं वर्तते। तो परिमाणं यदस्ति स गुणः वर्तते। तर्हि परमाणु शब्दस्य अनुपरिमाण रूपं परमाणुत्वं गुणः भवति प्रवृत्ति निमित्तम्। तर्हि परमाणु शब्दस्य प्रवृत्ति निमित्तं किं गुणः अस्ति अथवा जातिः वर्तते इति प्रश्नः भवति। तत्र मम्मटेन लिख्यते कि परमाणुत्वादयः ये सन्ति ते वैशेषिक मते परिमाण विशेषत्वेन अनुपरिमाण रूपत्वेन गुणाः भवन्तु नाम। अतः परमाणुत्वादिषु अनुपरिमाण रूपासु परमाणुत्वादिषु गुणत्वं यत् वर्तते तत् पारिभाषिकं वर्तते, वैशेषिक परिभाषया संज्ञया प्राप्तं वर्तते। यथा व्याकरणे वृद्धि संज्ञा
आ ऐ औ इति वर्णे कृता वर्तते। तो वृद्धि शब्दः तत्र पारिभाषिकः वर्तते। वृद्धि शब्द बोध्यत्वम् आकारादिषु आकारादिषु वृद्धि पद बोध्यत्वम् अकारादिषु गुणपद पद बोध्यत्वम् इति यदस्ति तत्पारिभाषिकं वर्तते। तथैव अत्र परमाणुत्वादीनां गुणत्वं पारिभाषिकं वर्तते। मम मम्मटस्य मते तु परमाणुत्वादयः जातयः एव सन्ति। यतो हि अत्र मते जातेः परिभाषा वर्तते पदार्थस्य प्राणप्रदो धर्मः जातिः। परमाणुः केवलं स्वरूपतः परमाणु शब्देन न व्यवह्रियते और परमाणुः नास्ति अपरमाणुः वर्तते इत्यपि न व्यवह्रियते, अपितु परमाणुत्व संबंधात् परमाणुत्ववत्तया ज्ञानात् परमाणु शब्देन व्यवह्रियते। अतः परमाणु गतम यत् परमाणुत्वं वर्तते स परमाणुत्वं जातिः एव अस्ति। एवं विभुत्वं परममहत्वं आकाशगतम आकाशत्वं जातिः एव वर्तते। यतो हि न आकाशः स्वरूपेण आकाशः नापि अनाकाशः, अपितु आकाशत्वात् आकाशत्वाभिसंबन्धात् स आकाशः उच्यते। अतः आकाश शब्देन यः व्यवहारः भवति तत्र कारणं वर्तते आकाशत्वरूपः तत्र स्थितः धर्मः। अतः वैशेषिक परिभाषा सिद्धं परमाणुत्वादिषु गुणत्वं भवतु नाम, किंतु अस्मन्मते मम्मटादीनां मते परमाणुत्वादि रूपः उपाधि धर्मः असौ जातिः एव वर्तते। पदार्थ प्राण प्रदत्वात्। यतो हि पदार्थे परमाणु प्रभृतिषु पदार्थेषु परमाण्वादि पदेन व्यवहार योग्यतायाः साधकः परमाणुत्वादिः एव भवति। यथा गोत्वस्य जातित्वं पूर्वं स्वीकृतं वाक्यपदीय वचनम् आश्रित्य कि नहि गौ स्वरूपेण गौ नाप्यगौ गोत्वाभिसंबन्धात् तु गौ, तथैव अत्रापि वक्तव्यं नहि परमाणुः स्वरूपेण परमाणुः नापि अपरमाणुः परमाणुत्वाभिसंबन्धात् तु परमाणुः इति उच्यते। एवमेव विभु विषये परम महत् शब्द विषयेपि चिन्तनीयम्। अत्र पंक्तौ आदिपदेन विभुत्वस्य परम महत्वस्य
आकाशत्वस्य च एवमादीनां धर्माणां ग्रहणं बोध्यम्। इत्थं परमाण्वादि शब्दाः अपि वस्तुतः जाति शब्दाः सन्ति, जाते बोधकाः शब्दाः सन्ति। येषां प्रवृत्ति निमित्तं परमाण्वादि जाति एव वर्तते। यदि तत्र गुणत्वं स्वीकरणीयं तर्हि गुणत्वं पारिभाषिकं तत्र वर्तते, वैशेषिक परिभाषा सिद्धं वर्तते। वैशेषिक मते भवतु नाम तत्र गुणत्वं, यतोहि तत्र परमाणुत्वादो गुणत्वस्य स्वीकारे वैशेषिक सिद्धान्तस्य विरोधः भवति। अतएव उक्तं परमाण्वादीनां तु गुणमध्यपाठात् अनुमहत दीर्घम ह्रस्वम् इति गुणानां मध्ये पाठात् परमाणुत्वादीनाम् अर्थात् अनुपरिमाणादीनां पारिभाषिकं गुणत्वं वर्तते। एवं परमाण्वादीनाम् इति पदे यत् परमाणुपदं वर्तते तत् भाव प्रधान निर्देशः अस्ति। अतः परमाणुत्वं ग्राह्यं, परमाणुनिष्ठं परमाणुत्वम् अनुपरिमाण रूपं पारिमाण्डल्य रूपं तत्र ग्राह्यं भवति। अतएव क्वचन काव्य प्रकाशेषु प्रकाशग्रन्थेषु परमाणुत्वादीनाम् इत्येव पाठः अस्ति। एवमेव मुकुलभट्टस्य अभिधावृत्तमातृका या वर्तते तत्रापि परमाणुत्वादीनाम् एव त्वघटितः एव तत्र पाठः समुपलभ्यते। यथाश्रुत पाठः यदि योजनीयः तर्हि एवं कर्तुं शक्यते। परमाण्वादीनाम् अर्थात् परमाण्वादि शब्दानां गुणमध्य पाठात् पारिभाषिकं गुणत्वं वर्तते, अर्थात् गुणशब्दत्वं वर्तते। गुणत्वम् इत्यत्र गुणशब्दत्वं, गुणबोधकत्वं, गुणवाचकत्वम् इत्यर्थः करणीयः भवति। कश्चनापि पाठः स्वीकरणीयः, किन्तु अर्थस्तु स एव स्वीकरणीयः, अर्थः स एव वर्तते इति अवधेयं भवति। इत्थं परमाण्वादीनां तु गुणमध्यपाठात् पारिभाषिकं गुणत्वम् इति विचारितम्। पुनः अग्रिमः ग्रन्थः वर्तते गुणक्रिया यदृच्छानां वस्तुतः एकरूपाणामपि आश्रयभेदात् भेद इव लक्ष्यते। यथैकस्य मुखस्य खड्गमुकुरतैलाद्यालम्बन भेदात्। अयं ग्रन्थः किमर्थः? अयं ग्रन्थः काम जिज्ञासां परिपूरयितुं मम्मटेन लिखितः इति अवधातव्यं भवति। तत्र एवं वर्तते, पूर्वम् उक्तं यत् शुक्ल शब्दस्य संकेतितः अर्थः शुक्ल गुणः भवति। तत्र शंका जायते, शुक्ल गुणः अपि नाना भवति। यथा गोव्यक्तयः नाना भवन्ति, अनन्ताः भवन्ति, तथैव शुक्ल गुणोऽपि अनन्तः। यथा शंखगतः शुक्लगुणः अन्यः, दुग्धगतः शुक्लगुणः अन्यः, हिमगतः शुक्लगुणः अन्यः। अत्र अनुभवः वर्तते कि शुक्ले यः शंखे यः शुक्लगुणः
स एव तत्र हिमे दुग्धे वा न प्रतीयते। भेद ज्ञाने कश्चन तत्र भेदः प्रतीयते। इत्थं नाना शुक्लगुणाः भवन्ति, तर्हि शुक्लगुणस्य शुक्लगुणव्यक्तौ यदि शक्तिग्रहः क्रियते तर्हि शुक्लगुणव्यक्तीनाम् आनन्त्यात् तथैव आनन्त्यरूपः दोषः व्यभिचाररूपः दोषश्च समापतति। शङ्खादिनिष्ठः सर्वः शुक्लगुणः एक एव वर्तते इति वक्तुं न शक्यते, यतो हि अनुभवः तथा नास्ति। अनुभवे भेदः प्रतीयते। अतः शुक्ल शब्दस्य संकेतितः अर्थः गुणव्यक्तिः अस्ति इति न स्वीकार्यम्, अपितु शुक्ल गुणव्यक्तिषु शुक्लत्वनामा या जातिः वर्तते सा जातिः एव शुक्लशब्दस्य संकेतितः अर्थः भवतु। शुक्लशब्दस्य संकेतग्रहः शुक्लगुणव्यक्तौ विद्यमाना वर्तते शुक्लत्वजाति तत्रैव अस्ति। एवं शुक्लशब्दस्यापि संकेतितः अर्थः शुक्लत्वम् एव सिद्ध्यति। तर्हि कथं पूर्वम् उक्तं शुक्लशब्दस्य संकेतितः अर्थः गुणः वर्तते इति। पुनश्च चलः इति शब्दः पूर्वं प्रयुक्तः। चलशब्दस्य संकेतितः अर्थः चलनक्रिया उक्ता। सा चलनक्रिया या वर्तते सापि भिन्ना एव वर्तते इति प्रत्यक्षम् अनुभूयते। यथा पुरुषस्य चलनं भिन्नं भवति। यदा स चलति तदा स पूर्वं दक्षिणं पादं चालयति प्रायेण। स्त्री यदि चलति तदा प्रायेण वामं पादं पूर्वं न्यस्यति। एवं पुरुषेष्वपि प्रत्येकं पुरुषस्य चलनं भिन्नं वर्तते। स्त्रीषु अपि प्रत्येकं स्त्रियाः चलनं भिन्नं वर्तते। अश्वस्य चलनं गोश्च चलनम् एकविधं नास्ति। एवं चलनक्रियारूपाः नाना व्यक्तयः सन्ति। अतः चलशब्दस्य संकेतः चलनक्रिया व्यक्तौ यदि क्रियते तर्हि पूर्ववदेव अत्रापि आनन्त्यं व्यभिचारश्च दोषः समापतति। अतः चलः शब्दस्य संकेतः चलनक्रिया व्यक्तिनिष्ठा चलनत्वजातिः वर्तते तत्रैव स्वीकरणीयः। एवं चलः शब्दस्यापि संकेतितः अर्थः चलनत्व जातिः एव वर्तते। अतः कथं पूर्वम् उक्तं चलः शब्दस्य संकेतितः अर्थः वर्तते चलनक्रिया, न तु चलनक्रियानिष्ठा चलनत्व जातिः इति। एवमेव गौ शुक्लश्चलो डित्थः इत्यत्र डित्थ शब्दः प्रयुक्तः। तस्य डित्थ शब्दस्य संकेतितः अर्थः संज्ञारूपः शब्दः स्वीकृतः। स संज्ञारूपः शब्दोऽपि भिन्नः भवति।
उच्चारण भेदात् वृद्धेन उच्चारितः वृद्धोच्चारित ध्वनि व्यक्तः डित्थस्फोट रूपः यः शब्दः स भिन्नतया प्रतीयते। एवं सुकेन उच्चारितः यः डित्थ शब्दः तेन व्यक्तः अपि डित्थ संज्ञारूपः स्फोटात्मकः शब्दः भिन्नतया प्रतीयते। इत्थम् उच्चारण भेदात् व्यक्ति भेद कृतोच्चारण भेदात् संज्ञायामपि भेदः अस्ति। एवं नानाडित्थ संज्ञाः सन्ति। अतः डित्थ शब्दस्य संकेतः तत्र डित्थत्व रूपा या जातिः वर्तते संज्ञा शब्द व्यक्ति निष्ठा तत्रैव संकेतग्रह स्वीकरणीयः अन्यथा अनन्त्य व्यभिचार रूपा दोषः भवति। किंच यस्य संज्ञा भवति स संगी व्यक्ति यः वर्तते सापि बाल वृद्ध यौवनाद्यवस्था भेदात् भिद्यते भिन्ना एव भवति। अतः या डित्थ व्यक्तिः बाल्ये सा यौवने भिद्यते वृद्धावस्थायां भिद्यते अवस्था भेदात् तत्र भेदः प्रतीतः भवति। अतः भेदे सत्यपि डित्थ डित्थ इति एकः यः व्यवहारः भवति तत्र कारणं तस्मिन् डित्थ व्यक्तौ विद्यमाना डित्थत्व जातिः अस्ति। अर्थात व्यक्ति भेदः यः भवति स तन्निष्ठस्य धर्मस्य जातित्वस्य साधकः भवति। एवं शुक्ल गुण व्यक्तयः अनेकाः सन्ति। एवं अनेकासु शुक्ल गुण व्यक्तिषु सत्वपि यद्वशात् शुक्ल शुक्ल इति अभिन्नम अभिधानं भवति, अभिन्नः व्यवहारः भवति, एवं अभिन्नश्च प्रत्ययः ज्ञानं भवति। तद शुक्ल गुण व्यक्तिनिष्ठं शुक्लत्वं जातिः वर्तते। एवं नाना चलन क्रियाः सन्ति। अतः चलन क्रियारूप व्यक्तिषु भिन्नास्वपि येन धर्मेण चलनं चलनम् इति व्यवहारः भवति स धर्मः जातिः वर्तते। एवमेव भिन्नास्वपि संज्ञा व्यक्तिषु डित्थादि संज्ञा व्यक्तिषु डित्थत्व रूपा जातिः अस्ति कि भिन्नास्वपि डित्थादि संज्ञा रूपासु व्यक्तिषु यद्वशेन डित्थ डित्थ इति व्यवहारः भवति सा डित्थ शब्द व्यक्तिषु विद्यमाना डित्थत्व जातिः अस्ति। एवमेव व्यक्तिः एति बाल्याद्यवस्था भेदात् भिन्नः प्रतीयते। अतः भिन्नास्त्वपि डित्थ व्यक्तिषु डित्थ डित्थ इति अभिन्नम् अभिधानम् अभिन्नः व्यवहारः एवं च अभिन्नः प्रत्ययः भवति, ज्ञानं भवति, तत्कारणं वर्तते डित्थत्व जातिः एव। इत्थं
गो शब्दस्य संकेतितः अर्थः यथा गोत्वजातिः एव वर्तते तथैव शुक्ल शब्दस्य शुक्लत्वजातिः, चल शब्दस्य चलन क्रियानिष्ठ चलत्वजातिः, एवं च दित्थ शब्दस्य संज्ञारूप शब्दनिष्ठा अथवा संगी व्यक्ति निष्ठा दित्थत्व जाति ही एव संकेतितः स्यात् इति भवति। एवं सर्वे शब्दाः जातिम् एव अभिधया प्रतिपादयन्ति, जातो एव संकेतः स्वीकरणीयः। तर्हि चतुष्टयी शब्दानां प्रवृत्तिः इति भाष्य सिद्धान्तः कथम उपन्यस्तः, यतो हि सर्वेषां शब्दानां प्रवृत्ति निमित्तम् अभिधा बोध्यं वाच्यं वा सामान्यमेव अर्थात जाति ही एव सिद्ध्यति। अस्याः जिज्ञासायाः शमनाय गुणक्रियायदृच्छाणाम् इति ग्रन्थः मम्मटेन लिखितः। तत्र लिख्यते यद वस्तुतः शंखे हिमे दुग्धे च शुक्लगुणः एक एव वर्तते। शुक्लगुण व्यक्ति ही एका एव अस्ति। तत्र भेद प्रतीतेः कारणं वर्तते आश्रयः। आश्रय भेदात् भेदः प्रतीयते। शंख रूपः पदार्थः दुग्धादि पदार्थेभ्यः भिन्नः अस्ति। किं कारणं? यतो हि शंखस्य कारणं वर्तते कश्चन अन्यः पदार्थः। शंखस्य उपादान कारणम् अन्यत् वर्तते, दुग्धादीनाम् उपादान कारणम् अन्यत् वर्तते। अत्र ज्ञातव्यं यत् पदार्थेषु भेदः यः भवति तत्र भेदस्य मूलं वर्तते कारणभेदः विरुद्ध धर्माध्यासश्च। घटः पटाद् भिद्यते, पटः घटाद् भिद्यते, भिन्नः भवति। भेदस्य हेतुः कः? तर्हि मम्मटेन पंचमोल्लासे उक्तं सोऽयं भेदो भेद हेतुर्वा यत् कारण भेदः विरुद्ध धर्माध्यासश्च। घटस्य कारणं भिन्नं मृत्तिका वर्तते, पटस्य कारणं भिन्नं तन्तवः सन्ति। अतः कारण भेदात् घटपटयो भेदः। एवमेव घटे घटत्वं वर्तते, पटे पटत्वं वर्तते। घटत्व पटत्व रूपौ धर्मौ ऐकाधिकरण्येन विरुद्धौ भवतः। एकस्मिन्नेव अधिकरणे घटत्वं पटत्वं च स्थातुं न शक्नोति। अतः विरुद्धः धर्मः घटत्व विरुद्धः धर्मः पटत्वम् अस्ति, पटत्वं पटे वर्तते, पटत्व विरुद्धः धर्मः घटत्वं घटे अस्ति। तत् कारणभेदः विरुद्ध धर्माध्यासश्च भेदस्य कारणं भवति। अत्र शंख दुग्ध हिमादयः पदार्थाः कारणभेदेन शंखत्वादि विरुद्ध धर्मभेदेन च भिन्नाः सन्ति। तर्हि शुक्लगुणस्य
ये आश्रयाः सन्ति ते भिन्न भिन्नाः सन्ति। वस्तुतः शुक्लगुण व्यक्तिः एका एव वर्तते। शुक्लगुण व्यक्तयः अनन्ताः न सन्ति, अपितु शुक्लगुणस्य ये आश्रयाः सन्ति तेषाम् आश्रयाणां भेदात् शुक्लगुणेऽपि भेदः प्रतीयते। यथा एक एव नटः कदाचित् रामरूपेण कदाचित् कृष्णरूपेण च आगच्छति, तत्र तत्तद् आहार्याणि गृहीत्वा स आगच्छति, किन्तु नटः वस्तुतः एक एव भवति। यथा कश्चन सज्जनः दुर्जन संसर्गे आगच्छति, तत्रापि दुर्जनत्वस्य प्रतीतिः अन्येषु जनेषु भवति। अयम दुर्जनेन सह निवसति वसति, अतः अत्रापि दुर्जनत्वम् अस्ति इति। एषा या भेदप्रतीतिः वर्तते सा आश्रय भेदकृता प्रतीतिः अस्ति। वस्तुतः शुक्लगुणः एक एव वर्तते, तत्र भेदप्रतीतिः भ्रमात्मिका अस्ति, भ्रमरूपा वर्तते। यथा एकमेव मुखं यदि खड्गे दृश्यते तर्हि तद्मुखं दीर्घं दृश्यते। खड्गः यः अस्ति नूतनः एवं च मालिन्यरहितः, तत्र मुखस्य प्रतिबिम्बं भवति, तर्हि मुखं तत्र दीर्घं प्रतीयते खड्गरूपाश्रयात्। मुकुरे यदि दृश्यते तर्हि दर्पणे यदि दृश्यते तर्हि दर्पणः यादृशः भवति तथैव मुखं दृश्यते। लघु अपि मुखं बृहद् दृश्यते, बृहदपि मुखं लघु दृश्यते। वर्तुलः यदि गोलाकारः दर्पणः भवति तर्हि स दर्पणः, तत्र वर्तुलं मुखं दृश्यते, वृत्तं मुखं दृश्यते। एवं तैलरूपः पदार्थः तत्र मुखम् अन्यदिव प्रतीयते। तो यथा खड्गादीनां भिन्नानाम् आश्रयाणां भेदात् एकमेव मुखं भिन्न भिन्न रूपेण प्रतीयते, एवं प्रतीतिमात्रेण मुखे वस्तुतः बिंबभूते मुखे कश्चन भेदः न भवति। तथैव शंखादिषु आश्रयेषु भिन्नत्वेन प्रतीयमानः अपि भिन्न शुक्लगुणः एक एव वर्तते। एवं चलनक्रियापि एका एव वर्तते, एवं संज्ञा अपि एका एव वर्तते। व्यक्तिः अपि वस्तुतः एका एव भवति। इत्थम् आश्रय भेदात् तत्र भेदः प्रतीयते। अतः व्यक्तिः एका वर्तते तर्हि एकस्यां व्यक्तौ तत्र जातित्वं स्वीकर्तुं न शक्यते। उक्तम् अस्ति व्यक्तेरभेदः यः भवति स जातेः बाधकः भवति। अतः शुक्लगुणस्य सर्वत्र स्थितस्य शुक्लगुणस्य सर्वत्र स्थितस्य चलनस्य सर्वत्र स्थितस्य दित्थरूप संज्ञा शब्दस्य च वास्तवम् एकत्वं वर्तते, किन्तु भिन्नत्वं यत् प्रतीयते तत् कारणं तत्र विभिन्नाः
आश्रयाः सन्ति। अतः अयं सिद्धान्तः स्थिरः भवति चतुष्टयी शब्दानां प्रवृत्तिः। अतः गो शब्दस्य प्रवृत्ति निमित्तं गोत्वं, शुक्ल शब्दस्य शुक्ल गुणः एव न तु शुक्ल गुणनिष्ठा शुक्लत्व जातिः। एवमेव चलः शब्दस्य प्रवृत्ति निमित्तं तत्र चलन क्रियावान वो क्रियावती या वर्तते, चलन क्रियावती या वर्तते व्यक्ति तत्र चलन क्रिया। एवं लित्थ शब्दस्य प्रवृत्ति निमित्तं संगीभूतायां व्यक्तौ संकेतिता संकेतेन निवेशितः स्फोटात्मकः डित्थ रूपः शब्दः। इदमेव प्रतिपादितं गुणक्रिया यदृच्छानाम्, अर्थात गुणस्य शुक्लादि गुणस्य क्रियायाः चलनादि क्रियायाः यदृच्छानां यदृच्छा सन्निवेशितानां शब्दानां धर्माणां वस्तुतः एक रूपाणां यथार्थतः एक रूपत्वं येषु वर्तते, तथापि आश्रय भेदात् शंखादीनां आश्रयानां भेदात् भेद इव लक्ष्यते। अत्र मम्मटेन इव शब्दः प्रयुक्तः, तेन भेद प्रतीतिः प्रमारूपा तत्र नास्ति। भ्रमात्मिका सा प्रतीतिः अप्रमारूपा प्रतीतिः वर्तते, तब भेद इव लक्ष्यते। यथा एकस्य मुखस्य खड्गः मुकुरः एवं तैलादि यदस्ति तद्रूपाणाम् आलम्बनानां भेदात् तत्र भेदः प्रतीयते। ये तु मीमांसकादयः भेद प्रतीतिं प्रमारूपां स्वीकुर्वन्ति, तेषां मते तु जातिः एव सर्वेषां शब्दानां प्रवृत्ति निमित्तम् इति कारिकायां सूचितम् अस्ति। संकेतितश्चतुर्भेदः जात्यादिः जातिरेव वा। तत्र जातिरेव वा इति यः सिद्धान्तः, स सिद्धान्तः अत्र कटाक्षितः खण्डितः। जातिरेव वा इति कारिकांशः यः वर्तते तस्य व्याख्यानम् अग्रिमे ग्रन्थे कृतम्। एवं अत्र निष्कर्षः भवति आलंकारिक मते शब्दस्य संकेतिताः अर्थाः उपाधयः भवन्ति, व्यक्तेः उपाधयः भवन्ति। ते जातिः गुणः क्रिया संज्ञारूपाश्च ते सन्ति। यस्यां कस्याञ्चित् व्यक्तौ यदि संकेतग्रहः स्वीक्रियते शब्दस्य, तदा तस्मात् शब्दात् व्यक्त्यन्तरस्य बोधः न भवेत्। किन्तु व्यक्त्यन्तरस्यापि बोधः अनुभव सिद्धः। अतः प्रतीयते यत् बालेन तत्र व्यक्ति विशेषे संकेतग्रहः न स्वीकृतः, अपितु व्यक्तौ विद्यमानं गोत्वादि रूपं यत् वर्तते, गोत्वादि रूपं सामान्यं जाति, तत्रैव संकेतग्रहः स्वीकृतः। एवं तस्मात् शब्दात् संकेतग्रहस्य अविषयस्यापि व्यक्तेः बोधस्य अनुभव सिद्धत्वेन संकेतग्रह
अर्थबोधयोः यः स्वीकृतः वर्तते कार्यकारणभावः तत्र व्यभिचारदोषः भवति। एवं च संकेतग्रहकाले गोत्वरूप सामान्य संबंधेन सामान्य लक्षणया प्रत्यासत्या अर्थात गोत्व सामान्य रूप संबंधेन उपस्थितासु अलौकिक प्रत्यक्ष विषयासु सर्वासु गो व्यक्तिषु यदि संकेतग्रह स्वीक्रियते तर्हि व्यभिचार दोषस्तु न भवति, किंतु अनंतासु व्यक्तिषु गो शब्दस्य शक्तेः संकेतग्रहस्य स्वीकारे गो शब्दे अनेकाः अभिधाः स्वीकरणीयाः भवन्ति, यतो हि अनेकाः व्यक्तयः तत्र संकेतग्रहस्य विषया जाताः। तस्मात् कारणात् अभिधानाम् अनंतानाम् अभिधानां कल्पनापत्तिः भवति। एवं आनन्त्यात् व्यभिचाराच्च उपाधिषु एव संकेतः स्वीक्रियते। किंच गौः शुक्लश्चलोडित्थ इत्यत्र समेषां शब्दानां व्यक्तो एव संकेतग्रहः यदि स्वीक्रियते तर्हि सर्वे शब्दाः व्यक्तिबोधकाः एव भवेयुः, तेषां पर्यायत्वं स्यात्। तथा घटकलशवत् योगपद्येन तेषां प्रयोगः न भवेत्। किंच भाष्यकृता यदुक्तं यत् एषां शब्दानां प्रवृत्ति निमित्तं चतुर्धा वर्तते इत्यपि संगतं न स्यात्। अतः व्यक्तेः उपाधिषु एव संकेतग्रहः स्वीकरणीयः। एवं च चत्वारः एते उपाधयः संकेतिताः सन्ति। अयमेव सिद्धान्तः आलंकारिकैः स्वीकृतः, विरोधालंकारादि व्यवस्था कृता च। एवं संकेतितश्चतुर्भेदः इति यः अंशः वर्तते स तु व्याख्यातः एव, किंतु गुणक्रिया इत्यादि ग्रंथः जातिरेव वा इति सिद्धान्तं खण्डयितुं लिखितः, तस्यापि अभिप्रायः यत्र प्रतिपादितः।